यस्य विषयः किञ्चित् इण्ट्रेस्टिङ्ग् अस्ति, कथमस्ति इति पश्यामः। तर्हि वयं किम् उक्तवन्तः, वयं ध्वनिम् उत्पादयामः, ध्वनिः अर्थः नास्ति, ध्वनिः अर्थः नास्ति, अर्थात् तत्र ध्वनीनां समूहः भवति, सः तु अर्थः नास्ति। यदा उदाहरणं, यदा स्नेहः, दुःखं, सन्तोषम्, आनन्दः, ये उक्तभावाः ध्वनौ भवति वा? एते सर्वे भावाः मया उक्ताः, आनन्दः, सुखं, दुःखम् इत्यादि सर्वं। परन्तु एतेषु कोऽपि वा विषयः उच्चारित ध्वनौ नास्ति। ते किं कुर्वन्ति, यः शृणोति अर्थं बोधयित्वा ते ध्वनयः विरमन्ति। ते अर्थाः न, ते केवलम् अर्थबोधकाः। ते अर्थं बोधयित्वा किं कुर्वन्ति, विरमन्ति एते शब्दाः। अर्थबोधः कुत्र भवति, अर्थबोधः यः शृणोति, श्रोता अस्ति, तस्य अन्तः भवति। तर्हि अर्थः ध्वनसमूहे नास्ति। अर्थः कुत्र भवति, अर्थः तु यः अनुभवति श्रोता, सः अनुभवति। तर्हि अत्र शब्दस्य श्रवणेन्द्रिय विषयक एक शब्दशक्ति, बुद्धौ यस्य विषयरूपेण भवति तादृश काचन अर्थशक्ति इति द्विधा भवति। किं किं भवति, एका शब्दशक्ति भवति, एका अर्थशक्ति भवति। किं भवति, शब्दस्य श्रवणेन्द्रिय विषयक एका शब्दशक्ति, बुद्धि विषया अर्थशक्ति। इदानीम् उच्चारितस्य शब्दस्य निमित्तं बुद्धिस्थं निमित्तम्, अर्थस्य निमित्तम् अर्थात यस्य अर्थबोधः जातः तस्य निमित्तम् उच्चारितः शब्दः इति भवति। द्विधा भवति। किं किं भवति, उच्चारितस्य शब्दस्य निमित्तं नाम बुद्धिस्थं निमित्तं, जातस्य अर्थबोधस्य निमित्तं नाम उच्चारितः शब्दः। तदेव वस्तुतः द्वौ शब्दौ इति। एकं निमित्तम् अपरन्तु श्रुतः शब्दः इति। प्रथम शब्दः सूक्ष्मः अस्ति, तद् वयं द्रष्टुं न शक्नुमः, तद् अन्तः तिष्ठति। इदानीं भवन्तः एकं वाक्यं वदन्ति, तर्हि तस्य वाक्यस्य निमित्तम् अन्तः भवति, तद् सूक्ष्ममस्ति, तद् वयं द्रष्टुं न शक्नुमः। द्वितीयः शब्दः स्थूलः अस्ति, तद् वयं श्रोतुं शक्नुमः। तर्हि प्रथमः शब्दः निमित्तरूपः शब्दः, सः शब्दः सूक्ष्मः। यः शब्दः श्रोतुं शक्यः अर्थबोधाय, सः शब्दः स्थूलः शब्दः। प्रथमः शब्दः सूक्ष्मः भवति, अगोचरः भवति, अक्रमः भवति। किं किं भवति, प्रथमः शब्दः अर्थात् निमित्तम्, उच्चारितस्य शब्दस्य निमित्तं कथं भवति, तत्तु सूक्ष्मं भवति, अगोचरः भवति। अगोचरः इत्युक्ते वयम् अनुभोक्तुं न शक्नुमः, अगोचरः न भवति। अनन्तरं किमस्ति, तद् किं भवति, क्रमः अपि नास्ति, तस्य क्रमः नास्ति, तद् अन्तः तिष्ठति निमित्तरूपेण।
तद् वयं पश्यतु एतदेव मम उच्चारितस्य शब्दस्य निमित्तम् इति अन्तस्तात् एवं निष्कास्य दर्शयितुं न शक्नोति। एतेन निमित्तेन अहम् एतद् वाक्यम् उक्तवान् इति तथा दर्शयितुं तत्र किमपि नास्ति, तत्र कोऽपि क्रमः नास्ति। सो प्रथमः शब्दस्य वैशिष्ट्यं नाम एतदस्ति। किम्? एतत् त्रयम्। द्वितीयं तु तथा नास्ति। द्वितीयः शब्दः नाम श्रुतः शब्दः, वैखरी। सः स्थूलः अस्ति, गोचरः अस्ति, सक्रमः च अस्ति। स्पष्टम्? अर्थात् द्वितीयः शब्दः उच्चारितः शब्दः, अर्थबोधकः शब्दः, श्रोता श्रुतवान्, सः शब्दः स्थूलः, गोचरः, अनन्तरं सक्रमः। पश्यतु, एतत् स्पष्टम् अभवत्। इदानीम् एकः शब्दः तद् उच्चारितस्य शब्दस्य निमित्तम् अन्तः भवति, सः सूक्ष्मः, अगोचरः, अक्रमः। द्वितीयः शब्दः वैखरी, वयं शृणुमः, तत्तु गोचरः, स्थूलः, सक्रमः इति भवति। तर्हि तत्र इदानीम् उच्चारितस्य शब्दस्य निमित्तम् अवबुद्धस्य अर्थस्य निमित्तम् इति शब्दस्वरूपद्वयमस्ति इति एतस्य श्लोकस्य आशयः। इदानीम् अहं चिन्तयामि एतद् भवन्तः इदानीं ज्ञातवन्तः स्युः। तर्हि प्रथमस्य नाम अस्ति अक्रमः, स्फोटः। द्वितीयः अस्ति सक्रमः, ध्वनिः इति अस्माकं विषयः। तदेव उपादान शब्देषु द्वौ शब्दौ स्तः इति शब्दविदः विदुः, शब्दशास्त्र पंडिताः वदन्ति, जानन्ति। तत्र तयोः एकः शब्दानां निमित्तम् अपरः अर्थे प्रयुज्यते इति श्लोकस्य आशयः। तावदेव एतस्य विवरणमस्ति। किञ्चित् दीर्घं विवरणमस्ति, अहं जानामि, परन्तु एतावत् दीर्घविवरणं न भवति चेत् एतस्य विषयस्य अवगमनं न भवति। इदानीम् अहं पश्यामि भवन्तः एतस्मिन् विषये किञ्चित् ज्ञातवन्तः स्युः सामान्यतः। अत्र विवरणमस्ति, एतत् मया प्रतिपादितं सर्वम् अत्र विवरणरूपेण दत्तं स्यात्, भवन्तः द्रष्टुं शक्नुवन्ति, अनन्तरं पठितुं शक्नुवन्ति। तर्हि व्यङ्ग्यव्यञ्जकरूपेण इति उक्तं तत्र। एतावदुक्त्वा वयम् अग्रे गच्छामः। श्लोकं पठामि, भवन्तः अपि पठन्तु। द्वावुपादानशब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरो अर्थे प्रयुज्यते। तदा अग्रिमं। तर्हि एतयोः शब्दयोः व्यङ्ग्यः व्यञ्जकः इति भेदः। व्यङ्ग्यव्यञ्जकशब्दयोः भेदमाह। अर्थात् अत्र अस्मिन् विषये कथमस्ति, यदा उच्चारितस्य शब्दस्य निमित्तं तदनन्तरम् अर्थावबोधस्य निमित्तम् इति शब्दस्वरूपद्वयम्, एतयोः स्वरूपयोः भेदः अस्ति, भेदः नास्ति इति पक्षद्वयमस्ति। तत्र एतयोः द्वयोः शब्दयोः स्वरूपभेदः अस्ति इति केचन वदन्ति, स्वरूपभेदः रूपभेदः नास्ति इति केचन वदन्ति। इति पक्षद्वयम्। एतद् द्वयमपि समानं, भेदः नास्ति, रूपभेदः नास्ति, समानम् इति एकः पक्षः। न एतद्द्वयं भिन्नमस्ति,
अर्थात् एतत् शब्दः भिन्नः एषः शब्दः भिन्नः इति भिन्नमस्ति इति अपरः पक्षः। तर्हि एवं पक्षद्वयम्। तस्मिन् पक्षद्वये इदानीं तस्य पक्षद्वयस्य विषये तत्र आचार्यः अग्रिमा कारिका भवति मतद्वयम् अत्र अस्ति। अग्रे पठामि अहम्। आत्मभेदस्तयो केचित् आत्मभेदः तयो केचित् अस्तीत्याहुः पुराणगाः अस्तीत्याहुः पुराणगाः बुद्धिभेदादभिन्नस्य बुद्धिभेदादभिन्नस्य भेदमेके प्रचक्षते। भेदमेके प्रचक्षते। पुनरेकवारम्। आत्मभेदस्थयो केचित् आत्मभेदस्तयो केचित् अस्तीत्याहुः पुराणगाः अस्तीत्याहुः पुराणगाः बुद्धिभेदादभिन्नस्य बुद्धिभेदादभिन्नस्य भेदमेके प्रचक्षते। भेदमेके प्रचक्षते। पश्यतु, आत्मभेदः तयोः केचित् अस्ति इति आहुः पुराणगाः। बुद्धिभेदाद् अभिन्नस्य भेदम् एके प्रचक्षते इति पदच्छेदः। सामान्य अन्वयार्थं पश्यामः, तदनन्तरं तस्य विवरणं करिष्यामि। केचित् पुराणगाः अर्थात् केचन प्राचीनाः आचार्याः। पुराणगाः इत्युक्ते प्राचीनाः आचार्याः। तयोः इत्युक्ते निमित्तप्रतिपादकयोः शब्दयोः। पूर्वं मया उक्तं निमित्तमेकम् अपरं तु प्रतिपादकं। वैखरी प्रतिपादकं नाम प्रतिपादयति इति अनेन प्रतिपादकम् इति वैखरी। तर्हि निमित्तप्रतिपादकयोः इति तयोः इत्युक्ते निमित्तप्रतिपादकयोः शब्दयोः। पूर्वं मया शब्दद्वयम् उक्तं तदेव। आत्मभेदः अस्ति इति आत्मभेदः स्वरूपभेदः एतद्वयं भिन्नं भिन्नम् अस्ति इति भेदद्वयम् अस्ति इति स्वरूपभेदम् अस्ति इति आहुः इत्युक्ते ते एवं कथयन्ति उक्तवन्तः। कस्य एतयोः निमित्तप्रतिपादकयोः शब्दयोः मध्ये आत्मभेदः अस्ति, स्वरूपभेदः अस्ति इति केचित् अभिन्नस्य शब्दस्य भेदं प्रचक्षते। तत्र बुद्धिभेदात् इत्युक्ते कस्य बुद्धिभेदात्? प्रयोक्तृश्रोत्रोः इति अस्माभिः तत्र अध्याहारः करणीयः। प्रयोक्ता अनन्तरं श्रोता। प्रयोक्तृश्रोत्रोः बुद्धिभेदात् प्रयोक्ता तस्य बुद्धि भिन्ना, श्रोता तस्य बुद्धि भिन्ना इति बुद्धिभेदः अस्ति इति कारणेन प्रयोक्तृबुद्धि भिन्ना, श्रोतृबुद्धि भिन्ना इति बुद्धिभेदात् अभिन्नस्य शब्दस्य, वस्तुतः शब्दः अभिन्नः, एवं निमित्तप्रतिपादक इति द्वयं नास्ति, अभिन्नः अस्ति सः शब्दः, तस्य अभिन्नस्य भेदं प्रचक्षते। भेदं प्रचक्षते। प्रचक्षते इत्युक्ते एवं दृश्यते, न स्वतः अस्ति इत्यर्थः। एवं भासते भेदः इति। पक्षद्वयम् अभवत्। एकः वदति
निमित्तप्रतिपादकयोः निश्चितरूपेण स्वरूपभेदः अस्ति इति एकं मतम्। अपरं मतम् अस्ति वस्तुतः एतौ द्वौ अपि समानौ, तत् केवलं प्रयोक्तृबुद्धि श्रोतृबुद्धि भेदेन भिन्नम् इव दृश्यते अथवा भिन्नम् इव भासते इति केषाञ्चन आचार्याणां मतम्। तत्र एवं तत्र विवरणम् अस्ति। तर्हि तत्र स्वरूपभेदं यः कथयति तस्मिन् विषये किञ्चित् वदामि। कथं तेषाम् आधारः इति वदन्ति, स्वरूपभेदः अस्ति इति ये वदन्ति तेषां विषये यदा स्वरूपभेदः नास्ति इति पक्षपातिनः एवं कथयन्ति। भवन्तः जानन्ति तत्र एवमस्ति, घटः अस्ति, घटस्य कारणं किमस्ति? कपालद्वयसंयोगः। एकः घटः, तस्य किं भवति? अर्धभागद्वयम्। अर्धभागद्वयम् अस्ति चेत् तत्र जलाहरणं न शक्यते। जलमाहर्तुं किम् आवश्यकं? घटः पूर्णः आवश्यकः। तर्हि कपालद्वयसंयोगः यदा भवति तदा घटः भवति। कपालद्वयसंयोगः घटकारणमिति तर्कसङ्ग्रहः। तर्हि कपाल भिन्न भिन्नं भवति चेत् जलम् आनयितुं न शक्यते। तर्हि कपालद्वयम् एकं, घटः भिन्नः। कपालद्वयेन जलं न आनयितुं शक्यते, परन्तु घटेन आनयितुं शक्यते। तर्हि तत्र भेदः दृश्यते। कपालद्वयम् इति भिन्नं, घटः इति भिन्नम् इति वयं भेदबुद्धिं द्रष्टुं शक्नुमः। परन्तु वस्तुतः भेदः अस्ति वा? वस्तुतः भेदः नास्ति। जलाहरणं कर्तुं तत् कपालद्वयसंयोगः आवश्यकः, परन्तु किं नास्ति तत्र? यदि वयम् एवं कर्तुं शक्नुमः, वक्तुः बुद्धौ यः कारणशब्दः भवति, श्रोतुः बुद्धौ यः कार्यशब्दः भवति, तद् भिन्नं भिन्नमिति वयं चिन्तयामः चेत् भिन्नं, तद् कल्पितभेदः इति तस्य अर्थस्य आशयः। तर्हि एवं तत्र किञ्चित् इतोपि विवरणं करणीयमस्ति। तर्हि तत्र इतोपि द्वित्रि उदाहरणानि तत्र दर्शयन्ति। तद् वस्तुतः बुद्धिभेदः इति वदति। तद् अभेदः अस्ति, केवलं बुद्धिभेदेन शब्दद्वयमिति दृश्यते इति। एतस्मिन् विषये अहम् इतोपि विवरणं करिष्यामि। विषयः समाप्तः नास्ति। तर्हि एवं पश्यामि, किञ्चित् अहम् अत्र इदानीं स्थगयामि। एतस्य किञ्चित् इतोपि विवरणम् अहम् अग्रिमे वर्गे करिष्यामि। अग्रिमे वर्गे किञ्चित् इतोपि विवरणं कृत्वा वयम् अग्रे गच्छामः। परन्तु सामान्य अन्वयार्थः मया इदानीं प्रतिपादितः। किं तयोः केचित् पुराणगाः तयोः अर्थात् निमित्तप्रतिपादकयोः शब्दयोः आत्मभेदः अस्ति इत्याहुः। एके केचन अन्ये अभिन्नस्य शब्दस्य बुद्धिभेदात् भेदं प्रचक्षते इति अन्ये वदन्ति इति सामान्यः एतस्य अर्थः। वयं किञ्चित् अत्र तिष्ठामः इदानीम्। अहम् अत्र तिष्ठामि। अग्रिमवर्गे एतस्य किञ्चित् इतोपि विवरणं कृत्वा वयम् अग्रे गच्छामः। इतोपि अग्रिमाः कारिकाः विवरणात्मिकाः कारिकाः भवन्ति। तद् सरलतया सर्वं वक्तुं न शक्यते, किञ्चित् विवरणम् अधिकं करणीयम्। यदा समयं वयं तत् कुर्मः। इदानीम् अत्र वयं स्थगयामः।